वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते सर्वेभ्यः स्वागतं याहरामि। अहं श्रीपाद सत्यनारायणमूर्तिः। अद्य वैयाकरण सिद्धांत लघुमंजूषायां सुबर्धवादे चतुर्थी प्रकरणे तादर्ध्ये चतुर्थी इत्यारभ्य नमस्स्वस्ति स्वाहा इति चतुर्थी प्रकरण पर्यन्तं पाठयामि। अस्य पाठस्य मुख्याः अंशाः भवन्ति तादर्ध्ये चतुर्थी इति वार्तिक व्याख्याने गदाधर भट्टाचार्याणां मतं किम् इति तत्र विचारः। ततः क्लुपि संपद्यमाने च इति वार्तिक व्याख्यानं भक्तिः ज्ञानात्मना परिणमते इति प्रयोगे विशेष प्रदर्शनम् उत्पातेन ज्ञापिते च हितयोगे च इति वचनद्वय व्याख्यानं। तदुत्तरं चतुर्थी विभक्ति विधायकं नमस्स्वस्ति स्वाहा इति सूत्रस्य व्याख्यानं। नमस्करोति देवान् तत्र चतुर्थी विभक्तिः कुतः न भवति इति विचारः। एते अस्य पाठस्य मुख्याः अंशाः। उपोद्घातः योपायदारु तत्र चतुर्थी विभक्तेः उपपादने भट्टाचार्याः व्युत्पत्तिवादे एवम् अभिप्रयन्ति। किमिति अत्र तादर्ध्ये चतुर्थी न तु संप्रदान चतुर्थी भवतु, तत्र विप्रतिपत्तिः नास्ति। अत्र तादर्ध्ये चतुर्थी न तु संप्रदान चतुर्थी। समभिव्याहृत पदार्थे तादर्ध्य विवक्षायां तद्वाचकात् पदात् चतुर्थी विभक्तिः। अत्र प्रयोजनं न जन्यत्वरूपम्। समभिव्याहृत पदार्थनिष्ठ व्यापारेच्छानुकूल इच्छा विषयत्वं तत्प्रयोजनत्वम्। अश्वाय घासः इत्यादौ तादर्ध्ये एव चतुर्थी इति भट्टाचार्यैः उपपादितम्। तत्र सुखाय पुण्यं नरकाय पापम् एतादृशानां प्रयोगानाम् असाधुत्वं वर्णितं वर्तते भट्टाचार्यैः। वस्तुतस्तु सुखाय पुण्यं नरकाय पापम् इत्यादीनां साधुत्वमेव इति मंजूषाकृत उपपादितं वर्तते। क्लुपि संपद्यमाने चतुर्थी विभक्ति विधायकं वार्तिकं भक्तिः ज्ञानाय कल्पते तदुदाहरणं। भक्तिः ज्ञानात्मना परिणमते। भक्तिः ज्ञानाय कल्पते, भक्तेः ज्ञानं कल्पते। अत्र को वा विशेषः इति विचारः। हितयोगे चतुर्थी वक्तव्या इति वार्तिकस्य व्याख्यानं। नमस्स्वस्ति स्वाहा इति सूत्रव्याख्यानं। नमः शब्दः त्यागार्थकोऽपि इति विशेष विचारः। नमस्करोति देवान् अत्र द्वितीया विभक्तिः दृश्यते, चतुर्थी विभक्तिः कुतो न भवति इति विचारः। व्युत्पत्तिवादे भट्टाचार्याः योपायदारु तादर्ध्ये चतुर्थी वाच्या इति वार्तिक व्याख्यान संदर्भे तत्र तादर्थ्यं नाम किं, कानि उदाहरणानि एतेषाम् उपपादनं कृतम्। तस्मिन् संदर्भे योपायदारु तत्र न संप्रदान चतुर्थी भवतु, तत् इष्टमेव। अपि तु तादर्ध्ये चतुर्थी वाच्या इति वार्तिकेन इति तैः उपपादनं कृतं। तादर्ध्ये चतुर्थी तादर्थ्यञ्च स एव अर्थः प्रयोजनं यस्य सः तदर्थः तत्त्वं तादर्थ्यम्। पूर्वस्मिन् पाठे उपपादितं वर्तते
तस्मै इदम् अर्थशब्देन नित्यसमासः तस्मै इदं तदर्थं तदर्थस्य भावः तादर्थ्यं परन्तु भट्टाचार्याः तादर्थ्यम् इत्यस्य विग्रहं कथं प्रदर्शयन्ति इत्युक्तौ स एव अर्थः प्रयोजनं यस्य सः तदर्थः इति सः स एव सः यूप एव अर्थः नाम प्रयोजनं यस्य दारुणः दारुशब्दवाच्यस्य तदेव तत्त्वं तादर्थ्यं स एव अर्थः यस्य तत् अथवा यस्य सः तदर्थः तदर्थस्य भावः तादर्थ्यं नाम यूपार्थत्वं तत्प्रयोजनकत्वं यूपार्थत्वम् इति फलति तत्प्रयोजनकत्वम् इति तात्पर्यार्थः समभिव्याहृत पदार्थे तादर्थ्य विवक्षायां तद्वाचक पदात् चतुर्थी विभक्तिः इति वार्तिकस्य अर्थः यथा यूपायदारु समभिव्याहृत दारु पदार्थे यूपार्थत्व विवक्षायां यूपशब्दात् चतुर्थी विभक्तौ यूपायदारु इति रूपं सिद्ध्यति उक्त तादर्थ्य लक्षणे प्रयोजनत्वं तत्र स एव अर्थः प्रयोजनम् इति किल तत्र प्रयोजनत्वं न जन्यत्वं यदि प्रयोजनपदेन जन्यत् रूपं स्वीक्रियेत प्रयोजनत्वं जन्यत्वं तर्हि दुःखस्य पापजन्यत्वात् दुःखाय पापम् इति प्रयोगापत्तिः इति आपत्तिः इति अभिप्रैति भट्टाचार्याः न चेष्टापत्तिः अर्थात् दुःखाय पापम् इति प्रयोगः नेष्यते नापि जन्यतया इच्छा विषयत्वम् अर्थात् दुःखादेः पापजन्यत्वेपि इच्छा विषयत्वं नास्ति अतः दुःखाय पापम् इति प्रयोगः वार्यते तत् प्रयोगवारणेपि स्वर्गाय पुण्यम् इति प्रयोगापत्तिः अर्थात् स्वर्गादेः पुण्यादिजन्यतया इच्छा विषयत्वं वर्तते अतः स्वर्गाय पुण्यम् इति प्रयोगापत्तिः न च इष्टापत्तिः अयमपि प्रयोगः नेष्यते तस्य प्रयोगस्य इष्टत्वे पक्तुं व्रजति इत्यर्थे पाकाय व्रजति इति प्रयोगनिर्वाहाय किं सूत्रं कृतं तुमर्थाच्च भाववचनात् इति सूत्रं कृतं तत्सूत्रप्रणयनं व्यर्थं स्यात् कुतः पाकादेः निरुक्तव्रजनाद्यर्थत्वेन पाकपदात् चतुर्थी सिद्ध्यति अतः पाकाय व्रजति इति रूपं सिद्ध्यति पुनः तुमर्थाच्च भाववचनात् इति सूत्रं व्यर्थं स्यात् अतः स्वर्गाय पुण्यम् इति प्रयोगः नेष्यते एवं दुःखाय पापम् इति प्रयोगोऽपि नेष्यते अयं भट्टाचार्याणाम् आशयः किञ्च समभिव्याहृत पदार्थनिष्ठ व्यापारेच्छानुकूल इच्छा विषयत्वं तत्प्रयोजनत्वं समभिव्याहृत पदार्थः दारु पदार्थः यूपाय दारु तत्प्रयोजनत्वं नाम तादर्थ्यम् इत्यत्र अर्थशब्दः वर्तते अतः तेन प्रयोजनमुच्यते किं तत् प्रयोजनत्वम् इत्युक्तौ समभिव्याहृत पदार्थनिष्ठ व्यापारेच्छानुकूल इच्छा विषयत्वं समन्वयं कुर्मः यूपाय दारु समभिव्याहृत पदार्थः दारु पदार्थः तन्निष्ठं यत् तक्षणादि व्यापार विषयक इच्छायाः जनकीभूता या
యూపేచ్ఛ తద్విషయత్వం యూపే వర్తతే తదేవ తత్ప్రయోజనత్వం. సమభివ్యాహృత పదార్థ దారు పదార్థ తన్నిష్టం తక్షణాది వ్యాపార విషయక ఇచ్ఛాయా జనకీభూత యా యూపేచ్ఛ తద్విషయత్వం కుత్ర వర్తతే యూపే వర్తతే తదేవ తత్ప్రయోజనత్వం. అత్ర యూపేచ్ఛయా తక్షణాది వ్యాపారేచ్ఛ జాయతే అతః యూపేచ్ఛాయాః తక్షణాది వ్యాపారేచ్ఛ జనకత్వం వర్తతే. యూపేచ్ఛాయాః తక్షణాది వ్యాపారేచ్ఛ జనకత్వం వర్తతే ఇతి తక్షణాది వ్యాపారేచ్ఛానుకూల ఇచ్ఛా విషయత్వం కస్య వర్తతే ఇదానీం యూపస్య వర్తతే. అతః తత్ప్రయోజనకత్వరూప తాదర్థ్యంచ తదిచ్ఛాధీన ఇచ్ఛా విషయ వ్యాపారాశ్రయత్వం. తత్ప్రయోజనకత్వం తాదర్థ్యం తత్ కీదృశం తదిచ్ఛాధీన ఇచ్ఛా విషయ వ్యాపారాశ్రయత్వం. దారుణః యూపేచ్ఛాధీన ఇచ్ఛా విషయ తక్షణాది వ్యాపారవత్తయా యూపార్థత్వమితి తద్వివక్షయా యూపపదాత్ చతుర్థీ విభక్తి యూపాయ దారు ఇతి. అత్ర యూపాయ చతుర్థ్యర్థః కః ఇత్యుక్తౌ ఇచ్ఛాధీన ఇచ్ఛా విషయ వ్యాపారాశ్రయత్వం చతుర్థ్యర్థః. ఏవంచ యూపాయ దారు తస్మాత్ వాక్యార్థః కీదృశः జాయతే ఇత్యుక్తౌ యూపేచ్ఛాధీన ఇచ్ఛా విషయ తక్షణాది వ్యాపారాశ్రయः దారు పదార్థः ఇతి వాక్యార్థः జాయతే. అధీనత్వం జన్యత్వం. ప్రథమేచ్ఛాయాం యూపాదేః ప్రకృత్యర్థస్య విషయతయా అన్వయः భవతి. యూపవిషయిని ఇచ్ఛా ఇది ఏవం రీత్యా సమన్వయः. ఏవం రంధనాయ స్థాలి యూపాయ దారు ఇతివత్ సమన్వయः. రంధనం నామ పాకः. తత్ర వ్యాపారः కः తండులధారణాదిः. ఏవంచ రంధన విషయక ఇచ్ఛాధీన ఇచ్ఛా విషయ తండులధారణాది వ్యాపారాశ్రయः కః స్థాళీ పదార్థः. స్థాళీ ఇతి బోధः జాయతే. పుణ్యాదేః స్వర్గేచ్ఛాధీన ఇచ్ఛా విషయ వ్యాపార అనాశ్రయత్వేన స్వర్గాయ పుణ్యం ఇత్యాది ప్రయోగానాం సాధుత్వం నాస్తి ఇది భట్టాచార్యాణం ఆశయः. వ్రజనాదేః పాకాయ వ్రజతి. వ్రజనాదేః పాకానుకూలత్వేపి పాకానుకూల వ్యాపార అనాశ్రయతయా పాకాయ వ్రజతి ఇత్యాదో తాదర్థ్యే చతుర్థీ న భవతి. తర్హి తత్ర చతుర్థీ కథం ఇత్యుక్తౌ తత్సంపాదనాయ తుమర్థాచ్య భావవచనాత్ ఇతి సూత్రం ఆరబ్ధం. అశ్వాయ ఘాసః ఇత్యాదో అశ్వపదస్య అశ్వభోజనార్థః ఘాసః ఇతి బోధాత్ అత్ర తాదర్థ్యే చతుర్థీ ఇది ఏవం వదంతి. వస్తుతస్తు మంజూషాకారస్య అయం ఆశయః. సుఖాయ పుణ్యం నరకాయ పాపం తాదృశానాం ప్రయోగానాం అసాధుత్వం ఇది భట్టాచార్యాः. తేపి ప్రయోగాः సాధవः ఇది మంజూషాకారస్య ఆశయः. కుతః పూర్వమపి ప్రతిపాదితం వర్తతే. కుతః అస్మద్గురుచరణానాం ఆశయः పూర్వం ప్రతిపాదితः. నాగేశస్య హృదయం తావత్ తాదర్థ్య శబ్దేన ఉపకార్యోపకారక భావ సంబంధ ఏవ తాదర్థ్య శబ్దేన ఉచ్యతే ఇతి.
एवञ्च उपकार्योपकारकभावस्यैव तादर्थ्यशब्दार्थत्वेन तस्य प्रयोगद्वयेपि कुत्र कुत्र नरकाय पापम् एवं सुखाय पुण्यम् इत्यादौ सत्वेन तादर्थ्य चतुर्थी प्रवृत्तौ बाधकं नास्ति। तर्हि तुल्ययुक्त्या पाकाय व्रजति तत्र तादर्थ्य चतुर्थ्या निर्वाहः भवति किल तुमर्थाच्च भाववचनात् इति सूत्रं किमर्थं तस्य वैयर्ध्यं किल इत्युक्तौ समाधीयते भाववचन गयादीनां तुमुनः अपवादत्वं भाववचन गयादीनां तुमुनः अपवादत्वम् एवञ्च तत्तुल्यार्थकत्वं वर्तते। तुमुनः अपवादत्वेन तुमुनः योऽयमर्थः तदर्थकत्वं भाववचन गयादीनां ततश्च तद्गया तादर्थ्यम् उच्यते। एवञ्च तादर्थ्य चतुर्थ्याः प्राप्तिः नास्ति उक्तार्थानाम् अप्रयोगः अप्रयोगेण प्रातिपदिकार्थे प्रथमा प्राप्नोति तद्बाधनेन चतुर्थी विधानाय किं सूत्रम् आवश्यकं तुमर्थाच्च भाववचनात् इति सूत्रम् आवश्यकम्। अतः सूत्रवैयर्ध्य भिया भट्टाचार्याणां यत् अर्थान्तरकल्पनं वर्तते तद्बलेन स्वर्गाय पुण्यम् इत्यादीनाम् असाधुत्व प्रतिपादनं नोचितम् इति मंजूषाकाराणाम् आशयः। क्लुपि संपद्यमाने इति वार्तिकम् चतुर्थी संप्रदाने इति सूत्रस्थं वार्तिकम्। संपत्तिः संपद्यमाने संपत्तिः अभूत प्रादुर्भावः उत्पत्तिः अत्र संपत्तिपदेन गृह्यते अभूत प्रादुर्भावः उत्पत्तिः। क्लुप्त्यर्थक धातुयोगे अभूत प्रादुर्भाव रूप उत्पत्ति कर्तरि वर्तमानात् प्रातिपदिकात् अनेन वार्तिकेन चतुर्थी विभक्तिः विधीयते। किमुदाहरणम् इत्युक्तौ भक्तिः ज्ञानाय कल्पते क्लुप् धातोः प्रयोगः वर्तते। कृपु सामर्थ्ये भवादि प्रकरणस्थः कल्पते कृपेः सामर्थ्य रूपार्थकत्वेपि प्रकृते तस्य ग्रहणं नास्ति। प्रकृत उदाहरणे उत्पत्तिः अर्थः उत्पत्तिः नाम पूर्वमुक्तम् अभूत प्रादुर्भाव रूपा उत्पत्तिः। एवं स्थिते केचित्तु किम् अभिप्रयन्ति कल्पतेः परिणामः अर्थः इति एवम् अभिप्रयन्ति परिणामरूपार्थं स्वीकुर्वन्ति। परिणामः नाम रूपांतर प्राप्तिः तदेकदेशे रूपांतरे ज्ञानादेः विकारस्य अभेदेन अन्वयः तेन ज्ञानपदात् द्वितीया प्राप्नोति। प्राप्ते तद्बाधनेन चतुर्थी विभक्तिः अनेन विधीयते। तत्र अस्वारस्यं प्रदर्शयति मंजूषाकारः प्रथमापवादः अत्र इति न तु द्वितीयापवादः इति तात्पर्यम् इति। प्रथमापवादः न तु द्वितीयापवादः। क्लुपि संपद्यमाने इति वार्तिकम्। क्लुपि इति सप्तम्यन्तम् संपूर्वकात् पद धातोः कर्तरि लटः शानच्
సంపద్య దివాదిత్వాత్ షన్ వికరణ ప్రత్యయః సంపదేః ఉత్పత్తిరేవ అర్థః ఏవంచ క్లుప్త్యర్థక ధాతుయోగే అభూత ప్రాదుర్భావ రూప ఉత్పత్తి కర్తరి వర్తమానాత్ ప్రాతిపదికాత్ చతుర్థీ విభక్తి అస్య వార్తికస్య అర్థః తాదృశం చ ప్రాతిపదికం వికార రూపమేవేతి వికారవాచకాత్ చతుర్థీ విభక్తి ఉదాహరణే స్పష్టం భవతి భక్తి జ్ఞానాయ కల్పతే అత్ర భక్తి జ్ఞానాయ జ్ఞానరూపే వికారే భక్తిరూప ప్రకృతేః ఆరోపః ఏవంచ కార్యే వికారే జ్ఞానే తత్కారణ భక్తేః ఆరోపాత్ ప్రకృతి వికృత్యోః అభేదః అతః తయోః సమానాధికరణ్యం ఉపపద్యతే తతశ్చ భక్త్యభిన్నం యత్ జ్ఞానం ఇతి తత్కర్తృకోత్పత్తిః భక్త్యభిన్నం యత్ జ్ఞానం తత్కర్తృకోత్పత్తిః ఇతి తతః భక్తిః జ్ఞానాయ కల్పతే ఇత్యస్మాత్ అర్థబోధः జాయతే అత్ర శంకా భవతి అభేదాన్వయం ప్రతి సమాన విభక్తికత్వస్య కారణత్వం భక్తి జ్ఞానాయ విరుద్ధ విభక్తికత్వేన కథం అత్ర భక్తేః జ్ఞానే అభేదేన అన్వయః భక్త్యభిన్నం యత్ జ్ఞానం విరుద్ధ విభక్తికత్వం అత్ర ఇది చేత్ సమాధీయతే అభేదేన అన్వయం ప్రతి విరుద్ధ విభక్తి రాహిత్యం నియామకం అత్ర విరుద్ధ విభక్తికత్వం కథం తర్హి అత్ర అభేదబోధః ఇత్యుక్తౌ ప్రకృతే భక్తి జ్ఞానం కల్పతే ఇది తత్ర ప్రాతిపదికార్థే ప్రథమా ప్రాప్నోతి ప్రథమాయాం ప్రాప్తాయాం చతుర్థీ విభక్తి విధీయతే అతః ప్రాతిపదికార్థ ఏవ అత్ర గ్రాహ్యః ఏవంచ అభేదోపపత్తిః ఇది ఏకం సమాధానం అథవా అభేదోపచారాత్ తథా తత్ర అన్వయః ఇతి వా యథా కథంచిత్ తత్ర సమాధాతవ్యం ఉదాహరణే భక్తి శబ్దేన దేవతారాధన రూపస్య గ్రహణం నాస్తి కుతః తస్య దేవతారాధన రూపస్య సాక్షాత్ తత్వజ్ఞాన సాధనత్వం నాస్తి అతః అత్ర భక్తిః నామ నిదిధ్యాసన రూప గ్రాహ్య కుతః ఏతస్యాః భక్తేః అవిద్యా నివృత్తి రూప ముక్తి సాధన బ్రహ్మజ్ఞాన సాధనతాయాః శృతి సిద్ధత్వం అతః భక్తిః జ్ఞానాయ కల్పతే ఇత్యత్ర ఏవం రీత్యా సమన్వయः కర్తవ్యः ప్రకృతి వికృత్యోః భేద వివక్షాయాం ప్రకృతి వికృతి భావ అప్రతీతేః చతుర్థ్యాః అప్రాప్త్యా అపాదానత్వ శక్తిమత్వేన భక్తిపదాత్ అపాదాన సంజ్ఞా పంచమీ విభక్తి భక్తేః జ్ఞానం కల్పతే కేన సూత్రేణ అపాదాన సంజ్ఞా జనికర్తుః ప్రకృతిః తేన సూత్రేణ అపాదాన సంజ్ఞా భక్త్యపాదానికా జ్ఞానకర్తృకా ఉత్పత్తిః ఇతి తతః బోధः జాయతే ప్రకృతి వికృతి భావ అభ్యుపగమేపి యదా భేద వివక్ష తదా జ్ఞానపదాత్ చతుర్థీ విభక్తి న భవతి కుతః ఇత్యుక్తౌ ఉపపద విభక్తేః కారక విభక్తిర్బలీయసి ప్రథమాయాః అపి కారక విభక్తిత్వం సిద్ధాంతితం అతః జ్ఞానరూపాత్ ప్రాతిపదికాత్ ప్రథమైవ
अभेदपक्षे विकारवाचकात् चतुर्थी भेदपक्षे प्रथमा इति व्यवस्था कैयटेन प्रदर्शिता वर्तते। विकृतेः प्रकृतिरूपारोपात् सामानाधिकरण्यं वदता अभेदविवक्षायामेव विकारवाचकात् चतुर्थी विभक्ति अभ्युपगता। अर्थात तत्र भक्ति ज्ञानाय सामानाधिकरण्यम् उपपादनीयं, विकृतेः प्रकृतिरूपारोपेण सामानाधिकरण्यम् उपपादितं, येन सामानाधिकरण्यम् एवं रीत्या उपपादितं तेन अभेदविवक्षायामेव विकारवाचकात् चतुर्थी विभक्तिः अंगीकृता। एवञ्च तावता तत्र प्रथमाबाधनेन चतुर्थी विधानस्य चारितार्थ्यम्। अतः चतुर्थी विधानस्य तत्र चरितार्थतया भेदविवक्षायाम् उपपदविभक्तेः कारकविभक्तिर्बलीयसी इति न्यायेन चतुर्थी बाधनेन विकारवाचकात् प्रथमा प्रवर्तते। तथा च अभेदविवक्षायां भक्तिः ज्ञानाय कल्पते। भेदविवक्षायां भक्ति शब्दात् जनिकर्तुः प्रकृतिः अपादान संज्ञा पंचमी विभक्तिः, ज्ञान शब्दात् प्रथमार्धे प्रातिपदिकार्धे प्रथमा भक्तेः ज्ञानं कल्पते इति प्रयोग व्यवस्था। भक्तिः ज्ञानात्मना परिणमते इत्यत्रापि प्रकृतवार्तिकेन चतुर्थी भवति वा न वा इति विचारः क्रियते। अत्र चतुर्थी न भवति। कुतः? ज्ञानात्मना। प्रथमतः शंका कथमिति उपपादयामि। भक्तिः ज्ञानात्मना परिणमते, प्रकृतवार्तिकेन चतुर्थी प्राप्नोति। कुतः? आत्मशब्दस्य स्वरूपवाचकतया भक्तिः ज्ञानाय कल्पते इत्यस्य यः अर्थः ज्ञानात्मना परिणमते इत्यस्यापि स एव अर्थः। अतः भक्तिः ज्ञानात्मना अत्र प्रयोगे चतुर्थी विभक्तिः कुतः न भवति इति आक्षेपः। तस्य समाधानमुच्यते ज्ञानात्मना। अत्र आत्मशब्दः तद्वृत्तिधर्मपरः न तु स्वरूपपरः। ज्ञानात्मना इत्यत्र वैशिष्ट्यं तृतीयार्थः। ज्ञानत्वविशिष्ट रूपांतर प्राप्तिः भक्ति कर्तृका इत्यर्थः। प्रकृते प्रकृति विकृति भाव अप्रतीतेः चतुर्थी विभक्तेः प्राप्तिः नास्ति। ज्ञानात्मना इत्यस्य ज्ञानत्वेन इत्यर्थकतया ज्ञानस्य विकारत्वेपि ज्ञानत्वस्य विकारत्वाभावेन प्रकृतवार्तिक प्रवृत्ति प्रयोजकस्य प्रकृति विकृति भावस्य अप्रतीत्या चतुर्थ्याः प्राप्तिः नास्ति। यत्र प्रकृति विकृति भावस्य प्रतीतिः तत्रैव ज्ञानत्वस्य विकारत्वं नास्ति। अतः चतुर्थ्याः आपत्तिः नास्ति। करणत्वाद्यभावेपि तर्हि ज्ञानात्मना तृतीया कथम् इत्युक्तौ प्रकृत्यादित्वात् तत्र तृतीया विभक्तिः। उत्पातेन ज्ञापिते च इति अन्यत् वार्तिकम्। उत्पातेन ज्ञाप्यमाने चतुर्थी वक्तव्या इति। वाताय कपिला विद्युत्, आतपाय अतिलोहिनी, कृष्णा सर्व विनाशाय, दुर्भिक्षाय सिता भवेत्। उत्पातेन
ज्ञाप्यमाने चतुर्थी कपिला विद्युत उत्पातः सः वातस्य लक्षणं भवति। अतः तेन ज्ञाप्यमाने वाते अर्थात ततः चतुर्थी विभक्तौ वाताय कपिला विद्युत इति। तत्र उत्पातः नाम प्राणिनां शुभाशुभ सूचकः भूतविकारः। पृथिव्यादि भूतपंचक विकारः उत्पातः। ज्ञाप्य ज्ञापक भावः अत्र चतुर्थ्यर्थः। तर्हि वाताय कपिला विद्युत वातरूप ज्ञाप्य ज्ञापिका विद्युत एवं तत्र बोधः जायते। हितयोगे च चतुर्थी वक्तव्या। हितयोगे चतुर्थी विभक्ति। विप्राय हितम् इष्टसाधनं हितपदार्थः। संबंधः चतुर्थ्यर्थः। विप्रसंबंधि हितम् इति बोधः। इयं चतुर्थी षष्ठ्याः अपवादभूता। हितयोगे च शब्दः वर्तते तेन सुखशब्दस्यापि ग्रहणं यथा विप्राय सुखम् इति। इदं वार्तिकं न अपूर्वं। कुतः चतुर्थी तदर्थार्थ बलिहित सुख रक्षितैः। तत्र हित सुख शब्दद्वयं वर्तते। हित सुख शब्दाभ्यां चतुर्थी समास विधानात् ज्ञापकेनैव चतुर्थी विभक्तिः सिद्ध्यति। अतः तस्य ज्ञापितस्य अर्थस्य अनुवादकम् इदं वार्तिकम्। नमः स्वस्ति स्वाहा स्वधा अलम वशयोगाच्च चतुर्थी विभक्ति विधायकं सूत्रम्। योगात् योगः युज्यते कर्मणि घञ्। नमः स्वस्ति इत्यादिभिः योगे नाम तैः युक्तात् चतुर्थी स्यात् इति सूत्रार्थः। यथा हरये नमः अहम् अपकृष्टः इति यज्ञानं तद्बोधनानुकूलः व्यापारः अत्र नमः पदार्थः। तत्र अपकर्षः यन्निष्ठः प्रयोक्तृपुरुषविशेषनिष्ठः। नमस्कार्यावधिक एव सः भासते। व्यापारः नमः व्यापारः प्रयोक्तृनिष्ठः प्रतीयते शब्दशक्ति स्वभावात्। अन्योच्चारितेन नमः पदमात्रेण अन्यदीयनतेः बोधनं भवति वा? न नैव भवति। अतः एवम् अत्र समन्वयः। अत्र व्यापारः इत्युक्तं प्रयोक्तृनिष्ठः व्यापारः करशिरः संयोगादिः व्यापारः। ईदृश शब्दप्रयोगश्च चतुर्थ्यर्थः उद्देश्यत्वम्। एवञ्च हरये नमः हर्युद्देश्यकः अपकृष्टत्वज्ञानबोधनानुकूलः व्यापारः इति बोधः जायते। नमः शब्दः त्यागार्थकोऽपि। एषोऽर्घ्यः शिवाय नमः। तत्र त्यागः नमः शब्दस्य अर्थः। त्यागः नाम स्वस्वत्वनिवृत्त्यनुकूलः व्यापारः। उद्देश्यत्वम् अत्रापि चतुर्थ्यर्थः। एषोऽर्घ्यः शिवाय नमः शिवोद्देश्यक त्यागविषयः अर्घ्यः इति बोधः जायते। उद्देश्यत्वञ्च विषयता विशेषरूपं न तु इच्छाविषयत्वरूपं। त्यागश्च वेदबोधितोद्देश्यकत्व स्वप्रयोगकर्तृकर्तृकत्वोपरक्त एव प्रकृते
प्रतीयते अत्र शब्दशक्ति स्वभावः अन्योच्चारित नमःशब्देन अन्यदीय द्रव्यत्यागस्य प्रतीतिः न भवति तर्हि श्रौतप्रयोगे तत्र ऋत्विग्भिः द्रव्यं तत्र दीयते तत्र कथं यजमानीयं द्रव्यम् इत्युक्तौ ऋत्विग्भिश्च यजमानीय तत्तद्द्रव्ये स्वीयत्वम् आरोप्यैव तत्र नमःशब्दः प्रयुज्यते वेदबोधित इत्युक्तत्वेन न नीचोद्देश्यके त्यागे नमःशब्दप्रयोगः न भवति अयं विषयः व्युत्पत्तिवादे विस्तृततया विवेचितः नमःशब्दस्य अर्थः त्यागः नमस्कारश्च येषोऽर्घ्यः शिवाय नमः इत्यादौ नमःशब्दस्य त्यागः अर्थः तेन स्वप्रयोक्तृ पुरुषकर्तृकत्व उपरागेणैव त्यागः अभिधीयते समन्वयं करोमि स्वं नमः पदं तथा च चैत्रोच्चारित नमः पदेन चैत्रकर्तृक एव त्यागः बोध्यते न तु अन्यकर्तृकः अन्योच्चारित नमः पदेन अन्यदीय त्यागः नैव बोध्यते किंच चैत्रोच्चारित नमः पदात् यदा त्यागबोधः भवति तदा तस्मिन् त्यागे त्यज्यमान द्रव्ये अन्यदीयत्वस्य संशयोऽपि न भवतीति नमः पदेन स्वोच्चारण कर्तृक एव त्यागः प्रत्यायते इत्यर्थः ऋत्विगुच्चारित नमः पदात् यजमानीय त्यागस्यैव बोधः भवति यथा ऋत्विजा च यजमानरूप पुरुषान्तरीय तत्तद्द्रव्यत्यागे स्वीयत्वम् आरोप्यैव पूजायां नमः पदं प्रयुज्यते स च आरोपः ऋत्विजः इदं द्रव्यं मदीयं न इत्याकारक स्वकीयत्वाभावज्ञान दशायामपि आहार्यतया उपपद्यते इति प्रतिनिधि प्रयुक्तस्य दानवाक्यस्येव पूजायां ऋत्विगुच्चारित नमः पदघटित वाक्यस्य बाधितार्थत्वेपि अदृष्टजनकत्वं न विरुद्धम् इति हरये नमः इत्यादौ संप्रदाने चतुर्थी इति तु न नमःशब्दार्थस्य क्रियात्वाभावात् उद्देश्यत्वस्य संबन्धत्वेन विवक्षायां देवानां नमः इति षष्ठी अत्र आक्षेपः क्रियते नमस्करोति देवान् नमःशब्दयोगात् चतुर्थी कुतो न भवति इति चेत् उच्यते उपपदविभक्तेः कारकविभक्तिर्बलीयसी अनेन न्यायेन कर्मणि द्वितीया अयं न्यायः अंतरांतरेण युक्तः इति सूत्रे भाष्ये वचनरूपेण पठितः अंतरंगन्यायमूलिका इयं परिभाषा इति कैयटः अभिप्रैति वस्तुतः तथा न वाचनिकी इयं परिभाषा कैयटोक्तरीत्या अस्य न्यायस्य उपपदविभक्तेः इति न्यायस्य अंतरंगन्यायमूलकत्वं स्यात् तर्हि स्वावधिक उत्कृष्टत्वबोधनरूपे नमः पदार्थे देवानां क्रियाकारक भाव संबंधेनैव अन्वयेन अंतरंग बहिरंग भावस्य वक्तुमशक्यतया तन्मूलक न्यायस्य प्रकृते प्रवृत्तेरभावेन भाष्ये अनेन न्यायेन चतुर्थी वारण परं यत् समाधानं तत्
असंगतं स्यात् अर्थात् नमस्यति देवान् तत्र चतुर्थी प्राप्नोति द्वितीया प्राप्नोति उभयोः प्राप्तयोः सत्याम् उपपदविभक्तेः इति न्यायेन तत्र चतुर्थी वारिता भाष्ये भवदुक्तरीत्या इदानीम् अंतरंग बहिरंग भावस्य प्रकृते उपपादयितुम् अशक्यत्वेन तन्न्यायस्य अप्रवृत्त्या तन्मूलगतन्यायस्य अप्रवृत्त्या तेन न्यायेन चतुर्थीवारणपरं भाष्यम् असंगतं स्यात् अतः इयं परिभाषा वाचनिकी नमः शब्दः द्योतकः वाचकः इति द्विधा दृश्यते अत्र नमः शब्दः द्योतकः द्योतकत्वं नाम स्वसमभिव्याहृतपदनिष्ठ शक्त्युद्बोधकत्वं द्योतकत्वं नमः पदार्थः अत्र क्री धातोरेव अर्थः एवञ्च स्वनिष्ठ अपकृष्टत्व प्रकारक बोधानुकूल व्यापारः नमः पदार्थः स्वविषय विषयावधित्व समानाधिकरण समवाय रूपेण फलतावच्छेदक संबंधेन स्वनिष्ठ अपकृष्टत्व ज्ञान बोध रूप फलाश्रयत्वात् देवानां कर्मत्वं स्वं नाम अपकृष्टत्व ज्ञान बोधः तद्विषयः अपकृष्टत्व ज्ञानं तद्विषयः अपकृष्टत्वं तदवधित्वं देवेषु एवं तादृश बोध समवायश्च देवेष्विति अवधित्व समवाययोः एकाधिकरण वृत्तित्व रूपं समानाधिकरण्यं वर्तते एवं नमः स्वस्ति स्वाहा प्रजाभ्यः स्वस्ति स्वस्ति शब्दः मंगलार्थः संबंधः चतुर्थ्यर्थः प्रजा संबंधी मंगलम् इति एवं स्वाहा स्वधादि योगे अनेन सूत्रेण चतुर्थी विभक्तिः सिद्ध्यति।